ఓం శ్రీమాత్రే నమః. దేవీ నారాయణ్యం దశకం 27. दैत्यः पुरा कश्चन दुर्गमाख्यः प्रासादितात् पद्मभवात् तपोभिः अवैदिकं वैदिकम् अप्यगृह्णन् मन्त्रं समस्तं दिवि सज्जयैषि वेदे गृहीते दितिजेन विप्राः श्रुतिस्थिरा विस्मृतवेदमन्त्राः सान्ध्यानि कर्माण्यपि नैव चक्रुः क्षितिस्त्ववेदाध्ययना बभूव। हृतेषु मन्त्रेषु अखिलेषु पूजा यज्ञादिभूमौ न कृतं मनुष्यैः पुरा अशक्तास्तदलाभखिन्ना दैत्येन युद्धे बलिना जिताश्च त्यक्त्वा दिवं ते गिरिगह्वरेषु निलीय वर्षाणि बहूनि निन्युः वृष्टेरभावाद्धरणी च शुष्का जलाशया तर्शनिपीडिता भूत्। सर्वे तृषार्तश्च हिमाद्रिमेत्य त्वां धन्यपूजानुतिभिर्भजन्तः प्रासादयामासुरनेककोटि ब्रह्माण्डकर्त्रीमखिलार्तिहन्त्रीं दृष्टा दयार्द्रा क्षितिशता त्वमेभिः पाश्रुवैर्शर्णवरात्रमूर्व्यां जलाशयान् पूर्णजलांश्च कर्ता जनाः शताक्षीत्यभिधां दधुस्ते क्षुत्पीडितानां च चराचराणां सर्वत्र नानाविधमन्नमिष्टं स्वादूनि मूलानि फलानि चादः शाकम्भरीति प्रथिता ततो भूः। दैत्यस्तु विज्ञाय समस्तमस्त्रशस्त्रैः स सैन्यैः प्रहरन् वपुस्ते रणाङ्गणे सायकविद्धगात्रः शब्दमूर्व्यां दुर्वत्पपात स चासुरात्मा खलु वेदमन्त्रान् चिरं पटस्त्वामभिवीक्षमाणः गतायुरावीर्यपरात्मिनि त्वयि अवापमुक्तिं मिषतां सुराणां वेदान् हृतानब्जभवानने त्वं पुनश्च निक्षिप्य जगत्सुराक्षं कृत्वानुता दैवगणैर्नरैश्च तुष्टातिरो भुः करुणार्द्रनेत्रा भक्तस्य वै दुर्गतिनाशिनी त्वं सुखप्रदा दुर्गमहन्त्रि मातः दुर्गेति नाम्ना विदिता च लोके विचित्ररूपास्तव देवि लीलाः। कोऽप्यस्ति चित्ते मम दुर्गमोऽयं ज्ञातस्त्वया नैव मया तु देवि यः सन्ततं द्रुह्यति मे तमाशु संहृत्य मां रक्ष नमो नमस्ते। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धोताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः बान्धवः शिवभक्ताश्च स्वदेशो भुवनत्रयं सौवर्णसिंहासनसंस्थितां शिवां त्रिलोचनां चन्द्रकलावतंसिकां शूलं कपालं निजमाहस्तयोः तदन्ययो खड्गमभीतिमुद्रिकां पाण्योर्दधानां मणिभूषोज्ज्वलां वासनं माल्यविलेपनाञ्चितं प्रसन्नवक्त्रं वरदेवतां मुदा ध्यायामि भक्त्या वनशङ्करीं। ततः शतेन नेत्राणां निरीक्ष्यामि यस्मिन्। कीर्तयिष्यन्ति मनुजासताक्षीमिति मां ततः। ततोऽहमखिलं लोकम् आत्मदेहसमुद्भवैः भरिष्यामि सुरः शाखैः आवृष्टिः प्राणधारकैः। शाकाम्बरीति विख्यातिं तदा यस्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यां महासुरम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय, जय आदिपराशक्ति की जय। ओम श्रीमात्रे नमः। जय कामाक्षी।